अणुबृहत्कृशस्थूलो गुणभिर्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः धारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्कुतभुः विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुस्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिः स्वस्तिभुक् स्वस्ति दक्षिणः सर्वदारिद्र्यशमनं श्रवणभक्तिमुक्तिदं राजवस्यकरं दिव्यं गृहद्गस्वरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनं परन्तानं निधीनं नित्यदायकं समस्तदेवसंसेव्यमानिमादृष्टसिद्धिदं किमत्र भक्तेन देवी प्रत्यक्षदायकं तव प्रीत्यर्थं वक्ष्यामि सामूहितमनाश्रमः अस्य श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्र महामन्त्रस्य महालक्ष्मीस्तु देवता क्षीं बीजं भुवनेश्वरी शक्तिः श्री महालक्ष्मी प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानं वन्दे पद्माकरं प्रसन्नवदनं सौभाग्यदं भाग्यदम् हस्ताभिमभयप्रदं मणिगणैः नाना विभूषितं भक्ताभीष्टफलप्रदं हरिहर ब्रह्मद्विसेवितं पार्श्वे पङ्कजं शङ्खपद्मयुक्तं सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतमांसि गन्धमानसोमे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धाविभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयं पद्मं शुचि स्वाहं सदं सदं धन्यं हिरण्मयं लक्ष्मीं नित्यपुष्टामिवावरम् आदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षी क्रोधसंवरम् अनुग्रहप्रदां बुद्धिमान्यां हरिवल्लभां अशोकमामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरी पद्मोद्भावां पद्मां किं पद्मनाभप्रियां